இன்று நாம் கேட்கும் வரங்களை நமக்கு வழங்கக்கூடிய வியாழக்கிழமையில் வந்திருக்கக்கூடிய குபேர வர சதுர்த்தி நன்னாள். நம்முடைய தீராத கஷ்டம் பணக்கஷ்டமாக இருந்தாலும் மனக்கஷ்டமாக இருந்தாலும் அந்த கஷ்டங்களை நீக்க வல்ல அற்புதமான தினம். அப்படிப்பட்ட இன்றைய தினம் பார்வதிக்கு பரமேஸ்வரனால் உபதேசிக்கப்பட்ட கணேச ஹிருதய ஸ்தோத்திரத்தை மனமுருகி உங்களுடைய பிரார்த்தனைகளை மனதில் வைத்துக்கொண்டு கேட்டாலே போதும், எப்பேற்பட்ட கஷ்டமும் விலகும். श्री गणेश हृदय कवचम् नमस्तस्मै गणेशाय सर्वविघ्न विनाशिने कार्यारम्भेषु सर्वेषु पूजितो यः सुरैरपि पार्वत्युवाच भगवन् देवदेवेश लोकानुग्रहकारकः इदानीं श्रोतुमिच्छामि कवचं यत्प्रकाशितम् एकाक्षरस्य मन्त्रस्य त्वया प्रीतेन चेतसा वदैदत्विधिवत्नेव यदि ते वल्लभास्म्यहम् ईश्वर उवाच शृणु देवि प्रवक्ष्यामि नाख्येयमपि ते ध्रुवम् एकाक्षरस्य मन्त्रस्य कवचं सर्वकामदम् यस्य स्मरणमात्रेण न विघ्नाः प्रभवन्ति त्रिकालमेककालं वा ये पठन्ति सदा नराः तेषां क्वापि भयं नास्ति संग्रामे संकटे गिरौ भूतवेतालरक्षोभिः ग्रहैश्चापि न बाध्यते इदं कवचमज्ञात्वा यो जपेद्गणनायकम् न च सिद्धिमवाप्नोति मूढो वर्षशतैरपि अघोरो मे यथा मन्त्रो मन्त्राणाम् उत्तमोत्तमः तथेदं कवचं देवी दुर्लभं भुवि मानवैः गोपनीयं प्रयत्नेन नाध्येयं यस्य कस्यचित् तव प्रीत्या मयेशानि कवचं कथ्यत्यद्भुतम् एकाक्षरस्य मन्त्रस्य गणकश्चर्षिरीरितः तृष्टुच्छन्दस्तु विघ्नेशो देवता परिकीर्तिता गम्भीजं शक्तिरोङ्कारः सर्वकामार्थसिद्धये सर्वविघ्नविनाशाय विनियोगस्तु कीर्तितः ध्यानम् रक्ताम्बोजस्वरूपं लसतरुणसरोजादिरूढं त्रिनेत्रम् पाशं चैवाङ्कुशं वा वरदमभयदं बाहुभिर्धारयन्तम् शक्त्या युक्तं गजास्यं मृदुतरजठरं नागयज्ञोपवीतम् देवं चन्द्रार्धचूडं सकलभयकरं विघ्नराजं नमामि गणेशो मे शिरः पातु फालं पातु गजाननः नेत्रे गणपतिः पातु गजकर्णश्रुती मम कपोलौ गणनाथस्तु घ्राणं गन्धर्वपूजितः मुखं मे सुमुखः पातु चिबुकं गिरिजासुतः जिह्वां पातु गणक्रीडो दन्तान् रक्षतु दुर्मुखः वाचं विनायकः पातु कण्ठं पातु मधुत्कटः स्कन्दौ पातु गजस्कन्दो बाहू मे विघ्ननाशनः हस्तौ रक्षतु हेरम्बो वक्षः पातु मगाबलः हृदयं मे गणपतिः उदरं मे मगोदरः नाभिं गम्भीरहृदयो पृष्ठं पातु सुरप्रियः कटिं मे विकटः पातु गुह्यं मे गुहपूजितः ऊरु मे पातु कौमारं जानुनी च गणाधिपः जङ्गे जयप्रदः पातु गुल्फौ मे दूर्जटिप्रियः चरणौ दुर्जयः पातु साङ्गं मे गणनायकः आमोदो मे ग्रदः पातु प्रमोदः पातु पृष्ठतः दक्षिणे पातु सिद्धीशो वामे विद्याधरार्चितः प्राच्यां रक्षतु मां नित्यं चिन्तामणिविनायकः आग्नेयां वक्रतुण्डो मे दक्षिणस्यामुमासुतः नैऋत्यां सर्वविघ्नेशो पातु नित्यं गणेश्वरः प्रतीच्यां सिद्धिदः पातु वायव्यां गजकर्णकः कौबेर्यां सर्वसिद्धीशो ईशान्याम् ईशनन्दनः ऊर्ध्वं विनायकः पातु अधो मूषकवागणः
दिवागोक्षीरधवलः पातु नित्यं गजाननः रात्रौ पातु गणक्रीडो सञ्जयो सुरवन्दितः पाशाङ्कुशाभयकरः सर्वतः पातु मां सदा ग्रगभूतपिशाचेभ्यो पातु नित्यं गणेश्वरः सत्त्वं रजस्तमो वाचं बुद्धिं ज्ञानं स्मृतिं दयाम् धर्मं चतुर्विधं लक्ष्मीं लज्जां कीर्तिं कुलं वपुः धनधान्यगृहान् तारान् पुत्रान् पौत्रान् सखींस्तदा एकदन्तोऽवतु श्रीमान् सर्वतः शङ्करात्मजः सिद्धिदं कीर्तिदं देवी प्रपटेन्नियतः शुचिः एककालं द्विकालं वा त्रिकालं वापि भक्तितः न तस्य दुर्लभं किञ्चित् त्रिषु लोकेषु विद्यते सर्वपापविनिर्मुक्तो जायते भुवि मानवः यं यं कामयते मर्त्यः सुदुर्लभमनोरथम् तं तं प्राप्नोति सकलं षण्मासान्नात्र संशयः मोगनस्तम्भनाकर्षमारणोच्चाटनं वशम् स्मरणादेव जायन्ते नात्र कार्या विचारणा सर्वविघ्नहरे देवी मृगपीडानिवारणम् सर्वशत्रुक्षयकरं सर्वापत्तिनिवारणम् ऋग्वेदं कवचं देवी यो जपेन्मन्त्रमुत्तमम् न वाच्यते स विघ्नौघै कदाचिदपि कुत्रचित् भूर्जे लिखित्वा विधिवत् धारयेद्यो नरः शुचिः एकभागोचिरकण्ठे पूजयित्वा गणाधिपम् एकाक्षरस्य मन्त्रस्य कवचं देवि दुर्लभम् यो धारयेन्महेशानि न विघ्नैरभिभूयते गणेशहृदयं नाम कवचं सर्वसिद्धिदम् पठेत्वा पाठयेत्वापि तस्य सिद्धिः करे स्थिता न प्रकाश्यं महेशानि कवचं यत्र कुत्रचित् दातव्यं भक्तियुक्ताय गुरुदेवपराय च इति श्रीरुद्रयामणे पार्वती परमेश्वर संवादे श्री गणेशहृदयं कवचं नाम स्तोत्रं सम्पूर्णम्।